इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः नरेन्द्रदत्तसेमवालः। आदौ मुख्यवार्ताः। लोकसभा मध्याह्न द्विवादनं यावत् स्थगिता, तत्र विपक्षी सदस्याः उच्चस्वरेण कोलाहलं कृतवन्तः। अनेन सहैव ते नैकविधानि फलकानि अपि प्रदर्शितवन्तः। केचन सदस्याः स्वस्थानात् उत्थाय सदनमध्ये आगतवन्तः। भारत शासनेन अद्य समुद्घोषितं यत् शासनस्य एतादृशी कापि योजना नास्ति यत्र केन्द्रीय विद्यालय परिसराणां स्थानान्तरणं भविष्यति। जुलाई मासे 95,944,00,000 वस्तु सेवा कर रूपेण सम्प्राप्तानि। केन्द्र सर्वकारः देशे मंकीपॉक्स संक्रमणस्य समीक्षायै अथ च सर्वकाराय आवश्यक परामर्शं प्रदातुं कार्यदलस्य नियोजनं कृतवान्। अपि च राष्ट्रिय ध्वज सम्पूर्ण राष्ट्राय गर्वस्य प्रतीकः अस्ति। राष्ट्रध्वजस्य सम्मानाय सम्पूर्ण देशे हर घर तिरंगा इत्यस्य कार्यक्रमस्य आयोजनं क्रियते। प्रियाः श्रोतारः, देशे कोविड महामारी संकटं इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, दैहिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विस्तरेण। लोकसभा मध्याह्न द्विवादनं यावत् स्थगिता, तत्र विपक्षी सदस्याः उच्चस्वरेण कोलाहलं कृतवन्तः। अनेन सहैव ते नैकविधानि फलकानि अपि प्रदर्शितवन्तः। केचन सदस्याः स्वस्थानात् उत्थाय सदनमध्ये आगतवन्तः। उभौ सदनस्य कार्यं द्वादशवादने स्थगितम्। कांग्रेस दलीय नेता अधीररंजन चौधरी किमपि वक्तुम् उत्थितवान्, परन्तु अध्यक्षेण किमपि वक्तुम् तस्मै अनुमति न प्रदत्ता। डीएमके सहितानि अन्यानि विपक्षिदलानि अपि कोलाहलं कुर्वन्तः सदनस्य मध्यभागे भागं प्रति आगतवन्तः। भारत शासनेन अद्य समुद्घोषितं यत् शासनस्य एतादृशी कापि योजना नास्ति यत्र केन्द्रीय विद्यालय परिसराणां स्थानान्तरणं भविष्यति। शिक्षामन्त्रिणा श्रीमता धर्मेन्द्र प्रधानवर्येण लोकसभायां स्वीये एकस्मिन् प्रत्युत्तरे लिखितरूपेण एतत् कथितम्। शिक्षामन्त्रिणा अस्मिन्नवसरे एतदपि कथितं यत् सर्वकारः केन्द्रीय विद्यालय संघटन विद्यालयेषु प्रवेश प्रक्रियाम् इतोऽपि व्यवस्थितां करिष्यति। तेन अग्रे कथितं यत् केन्द्रीय विद्यालय संघटनस्य स्वकीयं किञ्चित् वैशिष्ट्यम् अस्ति, तदनुसारमेव तत्र कार्यं प्रवर्तते। विशेषतया येऽस्माकं सैनिकाः येषाञ्च स्थानान्तरणं काले काले भवति तेषां बालकानां कृते केन्द्रीय विद्यालयेषु प्रवेशादि प्रक्रिया इतोऽपि सरलीक्रियते, येन ते कष्टं विना तत्र प्रवेशं स्वीकुर्युः। मालदीवस्य राष्ट्रपतिः इब्राहिम मोहम्मद सालेह चतुर्दिवसीयायां भारत यात्रायाम् अद्य नवदिल्लीं सम्प्राप्तवान्। केन्द्रीय मन्त्री डॉ संजीव बालियानः तस्य आतिथ्यम् अकरोत्। प्रधानमन्त्रिणः नरेन्द्र मोदिनः श्री सालेहस्य च मध्ये श्वः उपवेशनं भविष्यति, यस्मिन् विविध सन्धिपत्रेषु हस्ताक्षराणि भवितुं सम्भाव्यते। श्वः राष्ट्रपति भवने श्री सालेहस्य राष्ट्रपति द्रौपदी मुर्मुवर्यायै सह अपि संवाद कार्यक्रमः अस्ति। विदेशमन्त्री डॉ एस जयशंकरः अद्य मालदीवस्य राष्ट्राध्यक्षेण सह मिलिष्यन्ति। बुधवासरे श्री सालेहः मुम्बईं सम्प्राप्स्यति। संस्कृतवार्तायाः इदं संस्करणम् इदानीम् आकाशवाणीतः प्रसारिते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर इति चलदूरभाषतन्त्रांशे अपि उपलब्धो भविष्यति। जुलाई मासे 95,944,00,000 वस्तु सेवा कर रूपेण सम्प्राप्तानि। वित्त मन्त्रालयः प्रोक्तवान् यत् वस्तु सेवा कर व्यवस्थायाः नियोजनानन्तरं द्वितीयोऽयम् अवसरः यदा सर्वतोऽधिकं राजस्वं वस्तु सेवा कर रूपेण सम्प्राप्तम्।
अपि च विगत वर्षे जुलाई मासस्य तुलनायाम् अस्मिन् 28% वृद्धि समायाता। प्राप्त राजस्वे केन्द्रीय वस्तु सेवा कर राशि 150+7,25,000 राज्याणां वस्तु सेवा कर राशि 77,32,000 एकीकृत वस्तु सेवा कर राशि च 18,5,79,000 अस्ति। केन्द्र सर्वकारः देशे मंकीपॉक्स संक्रमणस्य समीक्षाय अथ च सर्वकाराय आवश्यक परामर्शं प्रदातुं कार्यदलस्य नियोजनं कृतवान्। इदं कार्यदलं एतत् संक्रमणं विरुध्य नैदानिक सुविधानां सूच्यौषधीकरणस्य संभावनानां च अन्वेषणं करिष्यति। संसद सचिवः केन्द्रीय स्वास्थ्य सचिवः प्रधानमंत्री कार्यालयस्य अपर सचिवः चेत्यादिभिः सह जाते उपवेशने अयं निर्णयः स्वीकृतः। अवधेयं यत् देशे अधुना यावत् चतुर्षु जनेषु मंकीपॉक्स संक्रमणस्य लक्षणानि सम्प्राप्तानि। एतेषु त्रीणि प्रकरणानि केरले, एकं दिल्ल्यां च सम्मुखम् आयातानि। केरले मंकीपॉक्स सदृशै लक्षणै पीडितः एकः युवकः मृत्युमुपगतः। अत्रानन्तरं राज्यस्य स्वास्थ्यमन्त्री वीना जॉर्ज इत्यनया उच्चस्तरीय परीक्षणाय आदेशः प्रदत्तः। अवधेयं यत् सप्ताहपूर्वमेव विश्व स्वास्थ्य संघटनेन इदं संक्रमणं वैश्विक आपातस्थितिम् इति समुद्घोषितमासीत्। राष्ट्रिय ध्वजः सम्पूर्ण राष्ट्राय गर्वस्य प्रतीकः अस्ति। राष्ट्रध्वजस्य सम्मानाय सम्पूर्ण देशे हर घर तिरंगा इत्यस्य कार्यक्रमस्य आयोजनं क्रियते। स्वतन्त्रतायाः अमृत महोत्सवान्तर्गतं संस्कृति मन्त्रालयेन एषः निर्णयः स्वीकृतः। अस्य कार्यक्रमस्यान्तर्गतं प्रत्येकं भारतीयजनः स्वगृहे राष्ट्रियध्वजम् उत्थापनाय प्रेरितः करिष्यते। श्वः आकाशवाणीतः प्रसारिते मन की बात इति कार्यक्रमे प्रधानमन्त्री नरेन्द्रमोदी स्वगृहेषु राष्ट्रियध्वजं संस्थाप्य हर घर तिरंगा अभियानं जनान्दोलने परिवर्तितुं जनानाम् आह्वानं कृतवान्। सर्वकारः पुनरेकदा प्रोक्तवान् यत् सदने सर्वेष्वेव विषयेषु चर्चायै सः प्रतिबद्धः अस्ति। सहैव तेन चर्चां विहाय पलायमानानि विपक्षिदलानि आरोपितानि। संसदः बहिः पत्रकारैः सह संवादे सूचना प्रसारण मन्त्री अनुराग ठाकुरः प्रोक्तवान् यत् वस्तूनां मूल्यवृद्धेः विषयः सदनस्य कार्यसूच्यां सम्मिलितः अस्ति, परञ्च विपक्षः चर्चायै तत्परः नास्ति। सः विपक्षिदलेषु आरोपं प्रत्यारोपयत् यत् विपक्षिदलानि चर्चां विहाय सदनस्य कार्याचरणं बाधितं कुर्वन्ति। संसदीय कार्यमंत्री प्रह्लाद जोशी अपि एवमेव विचारान् प्रकटितवान्। संसदः बहिः पत्रकारैः सह जायमाने संवादे सः प्रोक्तवान् यत् अस्मिन् सत्रे महत्वपूर्ण विधेयकाः पारिताः करिष्यन्ते। सः संसद कार्याचरणं सम्यग्रूपेण प्रवर्तितुं विपक्षिदलानि अध्यर्थितानि। देशे राष्ट्रव्यापी सूच्यौषध प्रदान अभियानान्तर्गतं 34,00,000+2,00,000 मिताः जनाः सूच्यौषधं प्राप्तवन्तः। स्वास्थ्य मन्त्रालयः उक्तवान् यत् 34,00,000+8,00,000 प्रायः सूच्यौषधानि विगत चतुर्विंशति होरासु प्रदत्तानि। एतावदेव काले 16,000+ जनाः महामार्याः मुक्ताः अभवन्। विगतासु चतुर्विंशति होरासु प्रायशः 16,000+ नूतन प्रकरणानि अपि पुष्टिंगतानि। सम्प्रति स्वस्थतामिति 98.48% अस्ति। अधुना क्रीडा वार्ता। अद्य क्रिकेट क्रीडा स्पर्धायां भारत वेस्टइंडीज दलयोर्मध्ये द्वितीया T20 स्पर्धा भारतीय समयानुसारं 8:00 PM सायं स्पर्धिष्यते। इति वार्ताः।